हरिकृष्ण श्रीमद्भगवद्गीता चेप्टर् नम्बर् टेन् वर्स् नम्बर् ट्वेण्टि वन् आदित्यानामहं विष्णु ज्योतिषां रविरञ्जुमा मरीचिर्मरुतामस्मि नक्षत्राणाम् अहं शशी आदित्यानामहं विष्णु ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणाम् अहं शशी आदित्यानामहं विष्णुं ज्योतिषां रविरंशुमान् मरीचि नक्षत्राण मह शशि अनुवाद में आदित्यों में विष्णु प्रकाशों में तेजस्वी सूर्य मरुतों में मरीचि तथा नक्षत्रों में चंद्रमा हूँ